येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्तीक्षणैर्गुणैर्महर्षिभिर्हर्दिवम् तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। साम्प्रतम् उत्तरकृतन्त प्रकरणे पदरुज विषस्पृशोखन्य इति सूत्रम् अस्माभिः दृष्टम्। तस्य उदाहरणानि अपि अस्माभिः दृष्टानि। वयं ततः अग्रे गच्छामः। तत्र अस्मिन् प्रकरणे अग्रिमं सूत्रमस्ति इदानीं भवतः स्क्रीन् मध्ये दृश्यते सृ स्थिरे इति सूत्रमस्ति। सृ स्थिरे इति अग्रिमं सूत्रम्। खञ्जप्रत्ययः एव विषयः अस्ति। विषयः स एव खञ्जप्रत्ययः भिन्नभिन्न अर्थेषु भवति, भिन्नभिन्न शब्दधातुभ्यः भवति, सामान्यतः भवति, विशेषतया भवति इति तस्य वैशिष्ट्यम्। इदानीं द्वित्रिसूत्राणि पुनः खञ्जविषये एव प्रतिपादनमस्ति। तत्र पश्यतु, सृ इति विषयः अस्ति। एतद् विशिष्टं सूत्रमस्ति। एकधातोः कृते, एकस्य धातोः कृते इदं सूत्रमस्ति। सृ इति लुप्तविभक्तिकमस्ति, अर्थात् तत्र विभक्तिनिर्देशः नास्ति। वयम् अष्टाध्यायी.com मध्ये पश्यामः। तत्र 3183 सृ स्थिरे इति द्विपदं सूत्रम्। तत्र खञ् इति अनुवर्तते। भवन्तः जानन्ति, खञ् इति अनुवर्तते पूर्वसूत्रात्। पदरुज विषस्पृशो खञ् इति सूत्रात् खञ् इति अनुवर्तते। कृत् इति अस्ति एव, कृततिङ् इति पूर्वं यदस्ति तत्। एतेषां सूत्राणाम् अधिकारः अस्ति प्रत्ययः परश्च आद्युदात्तश्च धातोः इति अधिकारः अस्ति। सृ इति धातुः अस्ति। सृ इति धातु भवन्तः जानन्ति। तत्र सृ इति धातु, तस्मात् सृगतौ इति धातु अत्र विषयः अस्ति। तदपि दर्शयामि। सृगतौ इति धातु, तस्मिन् विषये इदं सूत्रम्। सृगतौ इति धातुः अस्ति। क्षम्यताम्, सृ इति धातु विषयः। सृगतौ इति भुवादिप्रकरणे अयं धातुः सरति इति अस्ति। तस्य कुत्रचित् धावति इत्यपि प्रयोगः तस्य आदेशरूपेण आगत्य धावति इत्यपि प्रयोगः अस्ति। सः विषयः इदानीम् अत्रत्य विषयः नास्ति। सरति इति तस्य क्रियापदं, सरति इति प्रयोगः भवति। तर्हि अस्य धातोः विषये इदं सूत्रमस्ति। तर्हि तत्र उच्यते, तत्र सृ स्थिरे इति या काचित् क्रिया चिरस्थायी रूपेण भवति, तत्र एषा गमनक्रिया स्थायी रूपेण भवति इति तत्र तस्मिन् अर्थे, अर्थात् चिरस्थायी कर्तरि वाच्ये, चिरस्थायी तदेव स्थिरे कर्तरि वाच्ये इति उक्तम्। स्थिरे कर्तरि इत्युक्ते या क्रिया, एषा क्रिया या अत्र निर्दिश्यते, या क्रिया सा सततं चलति, निरन्तरं चलति, तदेव स्थायी, स्थिरे इत्यर्थस्य तत्र आशयः। अर्थात् चिरस्थायी अर्थे गम्यमाने, स्थायी अर्थे गम्यमाने इत्यर्थः। स्थायी अर्थे भवन्तः जानन्ति, पश्यतु, संसारः इति प्रयोगः अस्ति खलु। संसारः, संसारः इति किमस्ति? तत्र सारः इति शब्दः, तत्र सम् इति उपसर्गः, संसारः इति भवति। तर्हि निरन्तरं तत् चलति, निरन्तरं चलति। कुत्रापि अग्रिममेकम् उदाहरणमस्ति, तद् इतोपि विचित्रम् उदाहरणमस्ति, अतिसारः इति। अतिसारः इत्युक्ते डिसेण्ट्री इत्यर्थः। तत्रापि निरन्तरक्रिया भवति, तत्रापि निरन्तरक्रिया एव भवति, स्थायीरूपेण क्रिया भवति इति। अग्रे अस्ति तद् उदाहरणमस्ति, सारः व्याधि इति अस्ति। तर्हि अत्र इदानीं तस्य स्पष्टता जाता स्यात्। तर्हि
अतिसारः इव अत्र सारः इति शब्दः सारः इति संसारः इत्यादिषु यः सारशब्दः श्रूयते सः तर्हि स्थायीरूपेण निरन्तरं यच्चलति इत्यर्थे सृ धातोः चिरस्थायी कर्तरिवाच्ये इत्यर्थः तदेव स्थिरे स्थिरे इत्युक्ते चिरस्थायी कर्तरिवाच्ये इत्यर्थः तत्र कर्तरिवाच्ये धातोः सृ धातोः सर्तेः सर्तेः इत्युक्ते सृ धातोः इत्यर्थः स्थिरे कर्तरि सर्तेः खञ् स्यात् इत्यर्थः यथा पश्यतु सरति कालान्तरमिति सारः इति अस्ति बालमनोरमां पश्यामः सृस्थिरे लुप्तविभक्तिकमितम् इति उक्तं लुप्तविभक्तिकमित्युक्ते तत्र विभक्तिप्रत्ययः लुप्तः तत्र सूत्रे न दर्शितः वस्तुतः पञ्चम्यन्तशब्दः एषः लुप्तपञ्चमीकम् इत्यर्थः सृ धातोः इत्यर्थः सृ इत्युक्ते अत्र सूत्रे सृ इत्युक्ते सृ धातोः इति पञ्चमी परन्तु पञ्चमी विभक्ति अत्र न उल्लिखितमस्ति पञ्चमी विभक्तेः तत्र निर्देशः नास्ति किमर्थम् इत्युक्ते तादृशसन्दर्भेषु वयं किं वदामः लुप्तविभक्तिकः प्रयोगः एषः लुप्तविभक्तिकः प्रयोगः एषः इति अस्ति तर्हि तत्र एतद् भवता ज्ञातव्यं तत्र किमस्ति लुप्तविभक्तिकः पञ्चमी इति ज्ञातव्यं सृ इत्युक्ते अत्र पञ्चमी पञ्चमी विभक्ति सृ धातोः इत्यर्थः तदेव सर्तेः इति उक्तं सर्तेः इति रैट् तर्हि तदेव तत्र दत्तमस्ति पश्यतु स्थिरे कर्तरि इति स्थिरे कर्तृ इति विशेषणं न तु उपपदम् इत्यर्थः कर्तृविशेषणमस्ति चिरस्थायी कर्तरि इति तत्र तत्र उपपदम् इति अर्थः नास्ति तत्र किं वदामः वयं कर्तृविशेषणमस्ति तत् कर्ता यदा चिरस्थायी रूपेण तत् कार्यं तत्र भवति इति कर्तरिवाच्ये तत्र किं भवति सृ धातोः खञ् प्रत्ययः भवति इति उक्तं सृ सरति कालान्तरम् इति एककालात् अपरकालं प्रति निरन्तरया चिरस्थायी चलति इत्यर्थः सारः इत्युक्ते सारः इति शब्दस्य सरति कालान्तरम् इति सारः तदेव संसारः इति एककालात् अपरकालं प्रति तत् कुत्रापि न स्थगयति अर्थात् तस्य चलनं तु स्थायीरूपेण चलति इति कृत्वा चिरस्थायी कर्तरि वाच्ये इति उक्तं तत्र युज्यते तर्हि सारः इति शब्दः सृगतौ इति धातुः सृगतौ इति धातोः सृगतौ इति धातुः तत्र वयम् एकवारं पश्यामः अत्र अत्यन्तं सरलं रूपमस्ति रूपसिद्धिरपि दृष्ट्वा गन्तव्यं भवति अस्माभिः सृ इति धातु सृ धातोः खञ् प्रत्ययः भवति चेत् एवं भवति अहम् इदानीं खञ् प्रत्ययस्य अद्य आरम्भसमये अहं केवलं खञ् इति लिखामि अग्रे तु अ इत्येव लिखामि कारणम् अत्र अनुबन्धलोपे खञ् प्रत्ययस्य ञकारस्यापि लोपः भवति खकारस्यापि लोपः भवति तर्हि अवशिष्यते किम् अवशिष्यते सृ इति अवशिष्यते आ सृ आ इति भवति सृ आ इति स्थिते सृ आ इति स्थिते किं भवति अचोजिणिति इति वयं जानीमः ञित् अस्ति चेत् अचन्तधातोः वृद्धिः भवति चेत् ऋकारस्य वृद्धिः भवति चेत् उरण् रपरः इति रपरत्वमपि भवति तर्हि किं भवति सार इति भवति सार आ इति भवति मिलित्वा किं भवति सार इति भवति तस्माद् कृत्वोद्धितसमासश्च इति प्रातिपदिकसंज्ञा प्रथमा एकवचने सुप्रत्ययः सार सुप्रत्ययस्य ऋत्वे विसर्गे सारः इति रूपं भवति सारः इति एवं प्रक्रिया भवति प्रक्रिया इति महत्वपूर्णमस्ति तेन व्याजेन वयं पूर्वसूत्राणाम् एकवारं स्मरणमपि कर्तुं शक्नुमः इति कृत्वा अहं बुद्ध्या एव तत्र प्रक्रियाः दर्शयन् अस्मि तेन लाभः भवति अग्रे रैट् इति तत्र एकः विषयः अस्ति ततोपि केचन अन्ये केचन शब्दाः अपि तत्र दत्ताः सन्ति तदपि एकवारं पश्यामः तत्र अग्रिमं वार्तिकमस्ति तत्र व्याधि मत्स्य बलेषु च इति वक्तव्यम् इति एकं वार्तिकम् अर्थात् सारशब्दः तत्र सृ धातोः तत्र अस्मिन् अर्थे कस्मिन् अर्थे स्थिरे अर्थे तत्र पूर्वमुक्तं सृ धातोः खञ् प्रत्ययः भवति इति इदानीं किं वदति इत्युक्ते स्थिरार्थं विहाय
व्याधि इत्यर्थे, मत्स्य इत्यर्थे, बल इत्यर्थे च सृ धातोः खञ् प्रत्ययः भवति इति अर्थः। एतस्य वार्तिकस्य अर्थः। अर्थात् पूर्वं चिरस्थायी इति अर्थे उक्तमासीत्। तत्र तद्विहाय एतेषु अर्थेषु अपि किं भवति तत्र एतदेव पश्यन् अस्मि मनोरमायां सरति कालान्तरमिति तदेव स्थिर इति नोपपातं व्याधि इति वार्तिकमिदम् अस्थिरार्थमिति केवलं तावदेव दत्तं। वार्तिकार्थः तत्रैव पूर्णः, केवलम् अस्थिरार्थं स्थिरेतर। पूर्वं स्थिरार्थे सृ धातोः खञ् प्रत्ययः उक्तः। स्थिरार्थं विहाय तत्र किं भवति, कस्मिन् कस्मिन् अर्थे, केषु केषु अर्थेषु, व्याधि अनन्तरं मत्स्य अनन्तरं बलम् इति एतेषु अर्थेषु अपि किं भवति, खञ् प्रत्ययः भवति सृ धातोः इति तस्य आशयः। तत्र एक विशिष्टनियमः अस्ति। तत्र उपसर्गस्य खञि अमनुष्ये बहुलम् इति सूत्रम्। एतत् पूर्णसूत्रम् एवमस्ति। उपसर्गस्य खञ्यमनुष्ये बहुलम् इति सूत्रमस्ति। तद् अहं दर्शयामि, तत् सूत्रं दर्शयामि। तेन सूत्रेण अत्र एकः दीर्घः भवति। तत्र अति उपसर्गपूर्वक सृ धातु इति अत्र विषयः। अन्य सर्वं समानमस्ति। केवलम् अत्र एतत् करणीयं, किं करणीयम्, अति इति एक उपसर्गः भवति। तर्हि अत्र एवं केवलं तद् प्रक्रियां दर्शयितुम् अहं दर्शयामि। तर्हि अत्र अति इति भवति, अतिसार आ इति भवति। तर्हि अत्र एवं भवति, अतिसारः इति भवति, अतिसारः इति भवति। तत्र अत्रैव अयं नियमः अस्ति। एवम् एतादृशसन्दर्भे एकं सूत्रमस्ति। उपसर्गस्य एकनिमेषः पश्यामः वयम्। उपसर्गस्य खञि अमनुष्ये बहुलम् इति एकं सूत्रं स्मरतु। षष्ठाध्यायस्य तृतीयपादस्य 22-100तमं सूत्रम्। उपसर्गस्य खञि अमनुष्ये बहुलम् इति। उपसर्गस्य खञि प्रत्यये परे उपसर्गस्य अमनुष्ये मनुष्येतरवाची शब्दानां प्रयोगे तत्र किं भवति, तत्र दीर्घः भवति। उपसर्गस्य खञन्ते उत्तरपदे अमनुष्ये अभिधेये बहुलं दीर्घो भवति इति। अर्थात् बहुलम् इति वैकल्पिकमस्ति। अत्र एवं भवति, बहुलं दीर्घो भवति इति दीर्घः भवति। तत्र दीर्घः भवति चेत् तत्र उपसर्गस्य खञन्ते उत्तरपदे अमनुष्ये अभिधेये बहुलं दीर्घः भवति इति तत्र सूत्रं। तेन सूत्रेण तत्र किं भवति इत्युक्ते तत्र दीर्घः भवति। तत् पृच्छतु। अत्र विक्लेदः, विमार्गः, अपामार्गः, अत्र एवमस्ति परीपाकः इत्यादिवत्। अत्र वयं सामान्यतः लोके प्रयोगे अतिसारः इत्युच्यते। वैकल्पिकमस्ति, तद् बहुलमस्ति, परन्तु सामान्य एवम् एतस्य विकल्पेन दीर्घे तत्र एवं रूपं भवति, अतिसारः इति रूपं भवति। एवं भवति अतिसारः इति। तदेव तत्र दत्तमस्ति, अतिसारः व्याधिः इति। अतिसारः व्याधिः वयं जानीमः। अतिसारः व्याधिः इति अस्ति। व्याधिपर्यायवाची शब्दः एषः। तत्र एवमस्ति। तस्य अयं शब्दः यदा तत्र पश्यतु, वस्तुतः एतस्य अर्थः एवमस्ति, अतिशयेन सारयति इति अतिसारः। अतिशयेन सारयति। किं सारयति? यदा यस्य अतिसारः भवति तस्य उदरात् रुधिरादिकं गच्छति इत्यर्थः। तर्हि रुधिरादिकं रक्तादिकं अतिशयेन सारयति इति अतिसारः इति शब्दस्य व्युत्पत्ति। अस्य शब्दस्य व्युत्पत्ति एवं भवति। तदेव तत्र उक्तमस्ति भवतां पुस्तके। टेक्स्ट् मध्ये टेक्स्ट् मध्ये नास्ति, कुत्रचित् अस्ति वा? अस्तु अस्तु, भवन्तः तत् नोट् कृत्वा स्थापयन्तु। अत्र अस्ति रैट् तदेव पश्यन् अस्मि। अत्र पश्यतु, एतत् पश्यतु। रुधिरादिकम् अतिशयेन सारयति इत्यर्थः। कथम् अयम् अर्थः भवति? अत्र तु निच् नास्ति,
वस्तुतः सारयति इति प्रेरकक्रिया अस्ति, प्रयोजकक्रिया अस्ति, परन्तु अत्र निच् विधानं तु नास्ति एव। निच् विधानं नास्ति चेत् कथं सारयति इति अर्थः भवति इति कृत्वा इदं वाक्यं तत्र उपस्थापितमस्ति। सामान्यतः प्रयोजकं सारयति, सरति, सारयति, सारयति इति प्रयोजकक्रिया, परन्तु अत्र निच् नास्ति। तर्हि कथम् अतिसारः इत्यस्मात् सारयति इति अर्थं प्राप्नोति इति प्रश्नः। तर्हि तस्य उत्तरमस्ति, कुत्रचित् एवमस्ति, अन्तर्भावितण्यर्थः इति एकः विशेषः अस्ति। अन्तर्भावितण्यर्थः इत्युक्ते किं भवति इत्युक्ते सृधातोः प्रेरणार्थक निच् यदि भवति तर्हि यः अर्थः भवेत् तादृश अर्थः निच् प्रयोग अभावेपि प्राप्नोति। इत्युक्ते सः अर्थः तस्य अन्तर्भूतः इत्याशयः। तत्र निच् इति प्रत्यक्षतया तस्य प्रयोगः नास्ति, परन्तु निच् प्रत्ययस्य तद्भवन्तः जानन्ति, प्रयोजकक्रियानिमित्तं निच् इति प्रत्ययः भवति। यदा पठति, पाठयति, इत्यादि, वदति, वाचयति इत्यादि रूपाणि तत्र वादयति इत्यादि रूपेषु तत्र एकः निच् प्रत्ययः भवति। अयं निच् प्रत्ययः अत्र तु नास्ति, परन्तु सारयति इति अर्थः लभ्यते। तर्हि तस्य कारणम् इत्युक्ते कुत्रचिदेवं न्यर्थः अन्तर्भावितः भवति। अन्तर्भावितः महोदय अन्तर्चिपे हुए इत्युक्ते अन्तः यद्भवति सः अर्थः तस्य भावः अस्ति, गम्यमानमस्ति इति तस्य आशयः। तदेव अन्तर्भावितण्यत् इति वदति। तद्धातोः वैशिष्ट्यं तत् कुत्रचित् अन्यत्रापि दृश्येत। तर्हि इदानीं तावदेव अहं वदामि, यदा निच् प्रत्ययः भवति तस्मिन् काले यः अर्थः भवति तादृशः एव अर्थः निज अभावेपि भवति। तादृशधातवः अन्तर्भावितण्यर्थाः धातवः इति भवति। तर्हि अत्र सृधातु अन्तर्भावितण्यर्थः अस्ति। तस्मात् तत्र किं भवति, अतिशयेन सारयति इत्यर्थः भवति इति भवन्तः। तदेव तत्र वाक्यद्वयम्, अन्तर्भावितण्यर्थः अत्र सरति, रुधिरादिकम् अतिशयेन सारयति इत्यर्थः इति तस्य आशयः। तर्हि एवम् एतस्य वाक्यस्य विवरणं समाप्तम्। अतिसारो व्याधिः उपसर्गस्य इति दीर्घः अन्तर्भावितण्यर्थोऽत्र सरतिः रुधिरादिकम् अतिशयेन सारयति इति। इदानीं मत्स्यार्थे वाक्यं पदमस्ति विसारो मत्स्यः। विसारो मत्स्यः तत्र विशेषतया किमपि न करणीयम् अस्माभिः। वि इति उपसर्गः एतेन सह योजनीयः। प्रक्रिया तु अत्र अस्ति, अति इत्यस्य स्थाने वि इति करोति चेत् विसारः इति भवति। रैट्, विसारः इति विपूर्वकसृधातु। तत्र वि सृ व्याधिमत्स्यबलेषु चेति वाच्यम् इति वार्तिकेन तत्र खञ् प्रत्ययः भवति। तदनन्तरं यत्पूर्वं तदुक्तम् उपसर्गस्य धन्यमनुष्यबले इति तत्र दीर्घः भवति चेत् विसारः इति भवति। अत्र न भवति, अत्र उपसर्गस्य घन्यमनुष्ये, अत्र मनुष्येतर अस्ति खलु, तत्र बहुलशब्दस्य ग्रहणमस्ति। अत्र एवमस्ति, बहुलशब्दस्य एवम् अर्थः स्वीकरणीयः तस्मिन्। क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति इति बहुलं, तत्र बहुलग्रहणं तथा स्वीकरणीयमस्ति। कुत्र खनि खनि तत्र उपसर्गस्य खनि अमनुष्ये बहुलम् इति वस्तुतः नियमः पूर्णरूपेण न भवति। किमर्थं, तत्र बहुलग्रहणमस्ति। तस्मात् कुत्रचित् प्रवृत्ति कुत्रचित् अप्रवृत्ति अस्ति। अत्र अप्रवृत्ति अस्ति, अत्र विसारः इति प्रयोगः नास्ति, विसारः इत्येव प्रयोगः अस्ति। बहुलग्रहणं भवन्तः जानन्ति। किमर्थं, यदा तत्र चतुर्विधं बाहुलकं वदन्ति इति वयं जानीमः न। क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् विभाषा क्वचित् अन्यदेव इति तत्र अस्ति। अत्र प्रवृत्ति नास्ति, विसारः इत्यत्र तत्र दीर्घः नास्ति। अनन्तरं तृतीयम् उदाहरणमस्ति, तत्र सारः बले दृढांशे च इति। सारः इति अमरकोशानुसारं सारशब्दस्य अर्थः तत्र किमस्ति, बलम् इत्यर्थेपि प्रयुज्यते, दृढस्कन्धः इत्यर्थेपि तत्र प्रयुज्यते। सारशब्दस्य दृढांशे च इति तत्र उक्तमस्ति। तत्र सारे बले दृढांशे च, बले इत्युक्ते बलार्थकम्, अनन्तरं दृढांशे इत्युक्ते दृढस्कन्धः इति तादृशार्थे
इति प्रयुज्यते। कस्य शब्दस्य प्रयोगः सारशब्दस्य प्रयोगः तथापि अस्ति इत्यर्थः। इति तत्र सारो बले दृढांशे च इति एतेन सह तत्र तस्य विवरणं तावदेव अस्ति। अग्रिमं तत्र सूत्रमस्ति भावे इति सूत्रमस्ति। भावे इति सूत्रं तत्र भावे इति सूत्रस्य विवरणं वयं पश्यामः। तत्र किमस्ति भावे इति एकपदं सूत्रम्। भावे भावे इति सूत्रस्य अनुवृत्तिः अस्ति खञ् इति अनुवर्तते। भावार्थे खञ् विधीयते। अत्र भावार्थे खञ् विधानम् अस्ति। तत्र भावार्थे तत्र खञ् विधीयते इति विषयः। तस्यापि एकः प्रश्नः दृष्टः अत्र विसारे दीर्घः किमर्थं न भवति इति तस्य उत्तरं मया इदानीम् उक्तं। तत्र बहुलग्रहणमस्ति। भवन्तः जानन्ति चेत् वरं बहुलग्रहणस्य बहुलग्रहणम् इति अस्ति भो। कृदन्तकृत्यप्रकरणे कृत्यल्युटो बहुलम् इति एकं सूत्रमस्ति। तत्र भवन्तः गत्वा सिद्धान्तकौमुद्यां पश्यन्तु। तत्र एकः नियमः अस्ति। बहुलशब्दस्य अर्थः एवमस्ति। यदा यत्र वा इति अस्ति, अनन्तरं वैकल्पेन इति अस्ति, बहुलम् इति अस्ति। सूत्रेषु भिन्नभिन्नप्रकारेण आचार्यः वैकल्पिकविधिं प्रतिपादयति। तत्र वैकल्पिकविधिविधानार्थं द्वित्राणां शब्दानां प्रयोगम् आचार्यः करोति। तर्हि तत्र एकः शब्दः अस्ति बहुलम् इति शब्दः। बहुलम् इत्युक्ते विकल्पेन इत्यर्थः। विकल्पेन भवति पर्यायरूपेण। एतदपि भवितुमर्हति, एतदपि भवितुमर्हति इति वस्तुतः तस्य अर्थः। तत्र विकल्पेन दीर्घः इत्युक्ते तत्र वि इत्यपि भवितुमर्हति, वि इत्यपि भवितुमर्हति। परन्तु बहुलशब्दस्य ग्रहणेन आचार्यः किं बोधयितुमिच्छति इत्युक्ते बहुलशब्दं चतुर्था भवति। अर्थात् यत्र विकल्पः बहुलशब्देन उच्यते तत्र एवमस्ति। क्वचित् प्रवृत्ति, क्वचित् अप्रवृत्ति। कुत्रचित् यद् विधिः अस्ति तस्य प्रवृत्ति भवति, कुत्रचित् प्रवृत्ति न भवति, कुत्रचित् विकल्पविधि भवति। यदा अतिसारः अतिसारः इति द्वयमपि भवितुमर्हति वा? कुत्रचित् भवति, कुत्रचित् अत्र नास्ति। अत्र अतिसारः इत्येव तत्र दत्तः अस्ति। क्वचित् अन्यदेव, कुत्रचित् एतद्द्वयमपि न भवति, भिन्नमेव भवति इति। तत्र तादृशस्थानेषु बहुलम् इति प्रयोगः क्रियते। तर्हि क्वचित् प्रवृत्ति इत्यस्य उदाहरणमस्ति अतिसारः। तत्र तु दीर्घः प्रवृत्तः अस्ति, तत्र विकल्पः नास्ति, अतिसारः इत्येव। विसारः इत्यत्र क्वचित् अप्रवृत्ति। तत्र सूत्रेण दीर्घः विहितः, परन्तु सः विहितः अत्र नास्ति, अत्र प्रवृत्ति नास्ति। तस्मादेव ह्रस्वः अस्ति। तत्र दीर्घः नास्ति, कारणं क्वचित् अप्रवृत्ति इति अस्माभिः स्वीकरणीयम्। अत्र क्वचित् अप्रवृत्ति इति स्वीकरणीयम्। अर्थात् कुत्रचित् तस्य प्रवृत्ति नास्ति। पश्यतु, विकल्परूपाणां कथं भवति? वैकल्पिकरूपाणाम् एकत्रैव रूपद्वयं भवति, परन्तु तदा सर्वदा भवितव्यम् इति नास्ति। तादृशस्थाने आचार्यः बहुलशब्दस्य प्रयोगं करोति। वा इत्यस्य स्थाने, वा इत्यस्य स्थाने बहुलम् इति शब्दस्य प्रयोगं करोति चेत् तत्र एतस्य अर्थः एवमस्ति। तस्य कदाचित् रूपद्वयं भवति, कदाचित् प्रवृत्ति भवति, एकमेव रूपं भवति, कदाचित् अप्रवृत्ति भवति, एकमेव रूपं भवति इति। तर्हि कथम् अवगन्तुं शक्नुमः इति? अनुभवेन, प्रयोगज्ञानेन। प्रयोगः तदर्थमेव सर्वदा अहं वदामि भाषाप्रयोगः करणीयः, संस्कृतपुस्तकानाम् अध्ययनं करणीयं। तर्हि भाषाप्रयोगः सुलभः भवति। तदा वयम् अवगन्तुं शक्नुमः। वयं केवलं व्याकरणवर्गे एकघण्टां संस्कृतं शृणुमः इति अनन्तरं 23 घण्टाः संस्कृतेन सह कोऽपि सम्बन्धः एव नास्ति चेत् कोऽपि लाभः नास्ति। पठितव्याकरणांशः कस्मिन् पुस्तके कथं प्रयुक्तः इति पठनेन अवगन्तुं शक्यते। ज्ञातं खलु? भवन्तः एतदनन्तरं कमपि पुस्तकं पठति चेत् तत्र एतादृशाः शब्दाः भवन्ति, तदा तस्य प्राक्टिकल् नोलेड्ज् भवति। अर्थात् तत् पठित्वा अवगन्तुं शक्यते, अयम् अद्य प्रातःकाले महोदयः एतत् उक्तवान् आचार्यः, तर्हि एतस्य प्रयोगः एवं दृश्यते इति भवतां कनेक्षन् भवति। अन्यथा आदिनं भवतः प्रादेशिकभाषा जपं कुर्वन्ति,
जपः करोति अनन्तरं पुनः श्वः प्रातःकाले एतत् शृणोति चेत् एतेन कोऽपि लाभः नास्ति। एतस्य बूस्टिङ्ग् इत्युक्ते भवतः अन्यपुस्तकानां पठनम् अर्थात् अन्यविषयाणां पठनं संस्कृतमाध्यमेन, तर्हि भवन्तः एतत् तत्र कनेक्ट् कर्तुं शक्नुवन्ति। अन्यथा अधिकलाभः न भवति, अन्यथा तु केवलं श्रवणमात्रमेव भवति। अनन्तरम् एकसप्ताहानन्तरं सर्वं विस्मरति। एतस्य निरन्तरम् अध्ययनं करणीयम्। अस्तु नाम तदा भवन्तः अधिकतया अवगन्तुं शक्नुवन्ति इति एतस्य मम मम एक किं वदामः आनुषङ्गिकं वाक्यम् एतत्। एतद् गौण एतद् मुख्यमस्ति, तथापि अहम् आनुषङ्गिकम् इत्येव कथयामि, गौणम् इत्येव कथयामि। रैट्। इदानीं भावे अर्थे खञ् प्रत्ययः भवति। भावे अर्थे खञ् प्रत्ययः भवति इति अस्ति। भावार्थे खञ् इति वयं जानीमः, एतत् प्रसिद्धमस्ति। भावार्थे भावं दर्शयितुं खञ् प्रत्ययः भवति इति वयं तु जानीमः एव। तत्र भावार्थे खञ् प्रत्ययः तत्र किञ्चित् वक्तव्यमस्ति। पश्यतु, धातोः अवस्थाद्वयमस्ति। धातोः अवस्थाद्वयमस्ति। तत्र एका अवस्था अस्ति सिद्धावस्था, अपरा अवस्था अस्ति साध्यावस्था। एकावस्था अस्ति सिद्धावस्था, अपरा अवस्था अस्ति साध्यावस्था। तत्र एवमस्ति, क्रियान्तर आकांक्षा उत्थापकता, क्रियान्तर आकांक्षा अनुत्थापकता इति वाक्यद्वयम्। किं किमस्ति? एकं क्रियापदं श्रुत्वा पुनः अपरस्य क्रियापदस्य आकांक्षा भवति। इत्युक्ते वाक्यार्थः पूर्णरूपेण न भवति, तत्र इतोपि अपरस्य क्रियायाः आकांक्षा भवति। तदेव क्रियान्तर आकांक्षा इति। क्रियान्तर आकांक्षा इति क्रियान्तर आकांक्षा इति तत्र अहं दर्शयामि। यदा क्रियान्तर आकांक्षा भवति अनन्तरं क्रियान्तर आकांक्षा न भवति इति द्विधा भवति। यदा उदाहरणाय पश्यतु, अहमेकं क्रियापदम् अत्र लिखामि। पचति इति लिखितवान्, अथवा पचति इति एकं क्रियापदं लिखितवान्, अथवा त्यजति इति एकं क्रियापदं। पश्यतु, एतत् श्रुत्वा अस्मभ्यं किं न भवति? तत् सः अर्थः निश्चितः, सः अर्थः ज्ञातः। इदानीं सः अर्थः तु ज्ञातः। पचति, अत्र क्रियान्तर आकांक्षा नास्ति। अत्र कदाचित् नामरूपाणाम् आकांक्षा भवति, कारकाणाम् आकांक्षा भवति, किं पचति, कः पचति इत्यादिकं, परन्तु क्रियापदस्य आकांक्षा नास्ति। इत्युक्ते अत्र क्रियान्तर आकांक्षा अनुत्थापकता इति वदति। अर्थात् उत्थापकत्वं नास्ति, क्रियान्तर आकांक्षा नास्ति। क्रियान्तर आकांक्षा नास्ति चेत् सा क्रिया अस्ति, कीदृशी क्रिया भवति? सा क्रिया अस्ति किं वदामि, तस्य साध्यक्रिया इति वदति। साध्यावस्था, साध्या क्रिया इति उच्यते, अथवा साध्यावस्थापन्ना क्रिया एषा। अर्थात् अत्र किं नास्ति? क्रियान्तर आकांक्षा नास्ति इत्यर्थः। क्रियान्तराकांक्षानुत्थापकत्वं साध्यत्वम् इति भूषणसारः। भूषणसारग्रन्थे किमुक्तं? क्रियान्तर आकांक्षा अनुत्थापकत्वं साध्यत्वम् इति अस्ति। क्रियान्तर आकांक्षा अनुत्थापकत्वं साध्यत्वं। क्रियान्तर आकांक्षा उत्थापकत्वं भवति चेत् किं भवति? एतस्य विपरीतं किं भवति? सिद्धं भवति, सिद्धक्रिया। तर्हि एषा साध्यक्रिया। इदानीम् अपरं पश्यामः वयं। तत्र पश्यतु, पाकः इति एषापि क्रिया अस्ति। अत्रापि धातोः एव अस्ति, क्रियाविशेषणम् इति वयं वदामः, परन्तु क्रिया एव अस्ति। क्रियाविशेषणं तु क्रियाकार्यमेव करोति खलु। यदा एकविद्यालये हेड्मास्टर् अद्य नास्ति, तर्हि हेड्मास्टर् नास्ति चेत् अपर एक सीनियर टीचर् कृते हेड्मास्टर् इति प्रभारी इति ददाति। तर्हि हेड्मास्टर् कार्यं सः करोति, प्रभारी प्राचार्यः करोत्येव। तद्वद् अत्रापि क्रियाविशेषणमिति क्रियाकार्यमेव करोति। तत्र पाकः, अत्र पश्यतु, त्यागः इत्यादिकं भवति। परन्तु अत्र वैशिष्ट्यं नाम पाकः अनेन सह अपरस्याः क्रियायाः आकांक्षा भवति। पाकः इति नामरूपमस्ति, तर्हि क्रियान्तर आकांक्षा भवति। पाकः अस्ति,
पाकः चलति, पाकः भवति, पाकः अभवत्, पाकः भविष्यति वा इति क्रियान्तर आकांक्षा भवति। त्यागः अभवत्, त्यागः भविष्यति इत्यादि इत्यादि तत्र भवति। अर्थात् तत्र पाकः इत्युक्ते सति अथवा त्यागः इत्युक्ते सति पूर्णतः अस्माकम् आकांक्षा शान्ता न भवति। आकांक्षा शान्ता न भवति। तत्र क्रियान्तर आकांक्षा उत्थापकता अस्ति। क्रियान्तर आकांक्षा उत्थापः अस्ति। अर्थात् तत्र अग्रे किं भविष्यति इति तत्र पूर्ण अर्थबोधः न जातः। तर्हि तादृश अवस्थां प्राप्ता क्रिया अस्ति। सा क्रिया अस्ति कीदृशी क्रिया? तस्याः नाम अस्ति सिद्धा क्रिया इति। तर्हि पूर्वम् अस्ति अत्र साध्या क्रिया अथवा साध्यावस्था, द्वितीया क्रिया अस्ति सिद्धावस्था। एतस्य भूषणसारादिग्रन्थेषु वाक्यपदी भूषणसारे वा अथवा परमलघुमञ्जुषायां वा एतस्मिन् विषये अधिकविवरणमस्ति। उपरितनग्रन्थानाम् अध्ययनकाले भवन्तः एतद् अवगन्तुं शक्नुवन्ति। क्रियान्तराकाङ्क्षानुत्थापकत्वं साध्यत्वम् इति, तद्भिन्नं सिद्धत्वम् इति तत्र अस्ति। अर्थात् एषा पूर्वोक्तं साध्या क्रिया, अतः यद् दत्तमस्ति सा सिद्धा क्रिया। तर्हि अस्य किं वदामः? एषा अवस्था का अस्ति? साध्यावस्था इति भवति। एषा अवस्था का भवति? किं भवति? सिद्धावस्था इति भवति। तर्हि तदेव एतेन सह एषा अवस्था यस्य प्राप्ता अस्ति, एषा अवस्था सिद्धावस्था यस्याः धातोः अस्ति, सा धातुः किं भवति? सिद्धावस्थापन्ना इति शब्दः। तदेव सूत्रे अस्ति, भवन्तः अत्र द्रष्टुं शक्नुवन्ति। पश्यन्तु, सिद्धावस्थापन्ने। इदानीं सिद्धावस्था इति का इति भवन्तः ज्ञातवन्तः। यत्र सिद्धावस्था भवति, साध्यावस्था भवति चेत् तत्र न भवति। यदि भूधातु तस्य सिद्धावस्था अस्ति चेदेव अयं प्रत्ययः भवति। साध्यावस्थायां तिङादिप्रत्ययः भवति। साध्यावस्थायां कः प्रत्ययः भवति? तिङ् भवति खलु। त्यजति, पठति, लिखति इत्यादि साध्यक्रिया। पाकः, पट् इत्यादि इत्यादि अन्यत् सर्वं सिद्धक्रिया। तर्हि अत्र सिद्धावस्थापन्ने धात्वर्थे वाच्ये धातोः खञ् स्यात्। सिद्धावस्थायामेव खञ् भवति, कारणं तत्र क्रियान्तर आकांक्षा अस्ति। अर्थात् यत्र यत्र क्रियायाः क्रियान्तराकांक्षा सा सिद्धावस्थापन्ना, यत्र क्रियायाः क्रियान्तर अनाकांक्षा सा साध्यावस्थापन्ना इति तस्य विवरणं। यथा भवन्तः लिखित्वा स्थापयन्तु। यत्र क्रियायाः क्रियान्तर आकांक्षा सा सिद्धावस्थापन्ना, यत्र क्रियायाः क्रियान्तर आकांक्षा क्रियान्तर अनाकांक्षा सा साध्यावस्था इति तस्य विवरणम्। इति तस्य विवरणमस्ति। रैट्? ज्ञातवन्तः इति मन्ये। तर्हि अत्र एवमस्ति, सिद्धावस्थापन्ने धात्वर्थे वाच्ये धातोः खञ् प्रत्ययः स्यात्। तर्हि तस्य उदाहरणमस्ति पाकः, पाकौ। नामरूपमस्ति इति दर्शयितुं तत्र पाकः, पाकौ इति तत्र आदि इत्यादि इति तद् दर्शयितुमेव तत्र अस्ति। तर्हि कथं भवति तत्र रूपसिद्धिः इति भवन्तः जानन्ति। एतत् पच् धातु इदानीम् अहं पूर्वं यदा उक्तवान्, अहम् इदानीं पच् धातोः अर्थं डुपचष् पाके, डुपचष् पाके इति भवन्तः जानन्ति। पच् धातु डुपचष् धातुः अस्ति। पचति, पचते इति उभयपदी अस्ति। पचते इत्यपि प्रयोगः भवति, पचति इत्यपि भवति। इतः खञ् प्रत्ययः भवति चेत् अहं पूर्वम् उक्तवान्, इतः परं खञ् इति न लिखामि, अहं केवलम् अ इति लिखामि। खञ् इत्यर्थे अ इत्युक्ते खकार ञकारयोः लोपः। तर्हि पच अ इति भवति। पच अ इति स्थिते तत्र किं भवति? यथा पूर्वमुक्तं तत्र पच धातु, पच धातोः तत्र उपधा वृद्धिः भवति। उपधा वृद्धिः भवति केन सूत्रेण? अत उपधायाः। अत उपधायाः इति सूत्रेण तत्र उपधा वृद्धिः भवति। पाच अ इति भवति। चोः कु, चचोः कु
खिण्यतोः इति सूत्रं तद्ह्यः अपि मया उक्तं। तत्र चचोः कु खिण्यतोः इति सूत्रेण चकारस्य स्थाने ककारादेशः भवति। तर्हि पाक इति भवति। पाक तस्मात् प्रातिपदिकसंज्ञा प्रथमा एकवचने सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे विसर्गे पाकः इति रूपं भवति। पाकः इति रूपं भवति। एवम् अन्य यदा भज धातुः अस्ति चेत् भागः, रम धातोः खञि रामः इति रूपं भवति खलु। रम धातोः खञ् प्रत्ययः भवति चेत् रामः इति रूपं भवति। नश धातोः खञ् प्रत्ययः भवति चेत् नाशः इति रूपं भवति। पठ धातोः पाठः इत्यादि रूपाणि भवन्ति इत्यर्थः। किञ्चित् एतस्मिन् विषये अहं किञ्चित् वदामि। एतत् किञ्चित् वयं पश्यामः। पश्यतु, अत्र खञ् प्रत्ययविषये किञ्चित् केचन नियमाः यदा भवन्तः प्रयोगकाले द्रष्टव्याः। प्रायेण सर्वेभ्यः धातुभ्यः भवति खञ् प्रत्ययः। अयम् आर्धधातुकप्रत्ययः अस्ति, किञ्च ञित् अस्ति। कारणं स्वरित ञित् अस्ति खलु, आर्धधातुकः भवति। किं तिंशित् सार्वधातुकम् अस्ति, आर्धधातुकं शेषः। तर्हि अत्र आर्धधातुकप्रत्ययः एषः। ञिति प्रत्यये परे यानि वृद्ध्यादिकार्याणि उच्यन्ते तानि सर्वाणि धातोः भवन्ति। खञ् प्रत्ययस्य इडागमः न भवति। एवं खञ् प्रत्ययः भवति, सेट् न भवति, इडागमः न भवति। गकारस्य ञकारस्य च इत्संज्ञा भवति, आ इति शिष्यते। खञ्जन्तशब्दाः पुंसि प्रयुज्यन्ते, सामान्यतः पुंसि प्रयुज्यन्ते। तत्र स्त्रीलिङ्गादिप्रयोगः न भवति। एतावत् एतस्य प्राथमिकः नियमः खञ् प्रत्ययस्य प्रयोगे। एतत् अस्माभिः ज्ञातव्यम् अस्ति। तत्र कर्तृर्थे एव सामान्यतः भवति, परन्तु अन्येषु अर्थेषु भवति सामान्यतः कर्तृर्थे। कारण कर्तरिकृत् इति वयं जानीमः। केभ्यश्चित् धातुभ्यः कर्तृर्थे अयं प्रत्ययः भवति, भावार्थे अपि भवति। तत् इदानीं वयं दृष्टवन्तः। पद्यते असौ इति पादः, चलति इत्यर्थः। रुचति इति रोकः, वयं ह्यः दृष्टवन्तः। एतत् सर्वं एतत् सूत्रं वयं ह्यः दृष्टवन्तः। स्मरति खलु भवन्तः? पदरुच विषस्पृशो खञ् इति। पद्यते असौ इति पादः, पूर्वसूत्रं भवन्तः द्रष्टुं शक्नुवन्ति भवतां पुस्तके। पद्यते असौ इति पादः, रुचति इति रोगः, विशति इति वेषः, अनन्तरं पुनः स्पृशति इति स्पर्शः। स्पृशति इति स्पर्शः। कर्मार्थेऽपि भवति धातुभ्यः, तदग्रे वयं पठामः। एतस्मिन् अर्थेऽपि भवति। केभ्यश्चित् धातुभ्यः कर्मार्थे अयं प्रत्ययः। अधीयते यः सः अध्यायः, कर्मार्थे अस्ति तत्र। प्राप्स्यते यः सः इति प्रासः। संयूयते मिश्रीक्रियते यः सः इति तत्र संयावः इति अस्ति। तत्र पश्यतु, एतदेव इदानीं मया प्रतिपादितं। धातोः अर्थद्वयं। यदा धात्वर्थः द्वे अवस्थे तत्र भवतः। किं किं? सिद्धावस्थापन्नः धातुः, साध्यावस्थापन्नः धातुः इति द्विधा भवति। धात्वर्थे एवं भवति, सिद्धावस्थापन्नः, साध्यावस्थापन्नः। पश्यतु, एतत् सर्वं यथा मया प्रतिपादितं, केवलम् एक सारांशरूपेण एक चार्ट् मध्ये मया तत्र स्थापितमस्ति। सिद्धावस्थापन्नः धात्वर्थः इत्युक्ते यत्र क्रियायाः क्रियान्तराकाङ्क्षा सा सिद्धावस्थापन्ना क्रिया, यथा पाकः, त्यागः इत्यादयः। साध्यावस्थापन्नः धात्वर्थः नाम यत्र क्रियायाः क्रियान्तराकाङ्क्षा नास्ति, सा साध्यावस्थापन्ना क्रिया, यथा पचति, त्यजति। इदानीं भवन्तः पश्यन्तु, सिद्धावस्थापन्ने धात्वर्थे वाच्ये धातोः खञ् प्रत्ययः भवति। पश्यतु, पचनम् इति पाकः, त्यजनम् इति त्यागः, पठनं पाठः, रमणं रामः, भवनं भावः, नयनं नायः। अन्येषु अर्थेषु अपि भवति। तद् वयम् इदानीम् अग्रे पठामः। यदा करणार्थे इति अग्रिमसूत्रे वयम् इदानीं पठामः। करणे अर्थे भवति रज्यते अनेन इति रागः, नीयन्ते कार्याणि अनेन इति न्यायः, संह्रियन्ते अनेन इति संहारः। अपादाने अर्थे भी भवति।
अर्थात केवलम् एतत् कर्तरिकृत् इति अस्ति, परन्तु अन्येषु अर्थेषु अपि भवति। अपादाने अर्थे भवति। पश्यतु, उपेत्य अधीते यस्मात्, सः उपाध्यायः। उपेत्य अधीते यस्मात् इति, यस्य समीपं गत्वा उपेत्य अधीते यस्मात् इति उपाध्यायः इति। यदा इदानीं कालेज् मध्ये असिस्टेण्ट् प्रोफेसर्स् इत्यादयः भवन्ति खलु, ते सर्वे उपाध्यायाः। आहरन्ति रसम् अस्मात् इति आहारः। अधिकरणे अर्थे मृज्यते अस्मिन् इति मार्गः। अनन्तरं लिख्यते अस्मिन् इति लेखः इति अधिकरणे अर्थे प्रयुज्यते। तत्र केवलं केषाञ्चन धातूनां तत्र घञ् प्रत्ययः भवति चेत् कथं भवति रूपाणि इत्यपि दर्शितानि सन्ति। यदा धा धातोः खञ् प्रत्ययः भवति चेत् तत्र एक युक् इति आगमः भवति। आतो युक् चिण्कृतोः इति युक् आगमः भवति। तेन दायः, धायः, स्थायः, पायः इत्यादि रूपाणि भवन्ति। पाधातु पिबति, पाधातोः पायः इति भवति। स्थाधातोः स्थायः इति भवति। धाधातोः धायः इति खञ्जन्तरूपं भवति। इकारान्तधातूनां विषये अपि एवमेव अस्ति। इकारस्य तत्र वृद्धिः भवति। इकारस्य एकक्षणम्, इकारस्य तत्र वृद्धिः भवति। तर्हि किं भवति, कथं भवति रूपाणि इति पश्यन्तु। तत्र ऐ इकारस्य वृद्धिः भवति, ऐ भवति, ऐकारस्य अचिपरे आय इति आदेशः भवति। सामान्य नियमाः एतस्य रूपस्य एतस्य प्रत्ययस्य प्रयोगः बहुशः भवति इति कृत्वा अहम् एतत् सर्वं दर्शितवान्। पश्यतु, अत्र नि चि, नि उपसर्गपूर्वक ची धातु खञ् प्रत्ययः, तत्र किं भवति, चाय, चाय शब्दः भवति। चाय इति अस्माकं यदा पिबति चायं नास्ति तथा न चिन्तयन्तु। यदा चाय शब्दस्य व्युत्पत्ति अद्य प्रातःकाले आचार्यः पाठितवान् इति न वदतु। अत्र चिञ् चयने इति धातोः अस्ति। निचायः इति परिमाणार्थे भवति। तत्र निचायः इत्युक्ते परिमाणः इत्यर्थः। श्री खञ् इति श्राय इति भवति। श्रायः आश्रयः। परि इ खञ् इति भवति पर्याय, पर्यायः क्रमः। अधि इ खञ् इति तत्र अध्यायः। पर्यायः इति शब्दः इतः व्युत्पन्नः शब्दः। परि पूर्वक इ धातु, तस्मात् पर्यायः इति। ईकारान्तधातोः अपि भवति। ईकारान्तधातोः अपि भवति। तत्रापि ईकारस्य वृद्धिः भवति। ऐकारः, ऐकारस्य यदि अच् प्रत्यय अच् परः अस्ति चेत् आयादेशः भवति। यदा उदाहरणाय नि, नायः, तत्र उत्तुपसर्गः भवति चेत् उन्नायः, परि उपसर्गः भवति चेत् परिणायः। शी इति धातुः अस्ति चेत् शायः, विशायः, उपशायः। दि इति धातुः अस्ति चेत् तत्र दायः। उकारान्तधातूनां प्रयोगे किञ्चित् वैशिष्ट्यं नाम किमस्ति, उकारस्य वृद्धिः औ भवति, आवादेशः भवति। स्तु धातु, तर्हि किं भवति, सम उपसर्ग, संस्थावः, समेत्य संस्तुवन्ति यस्मिन् देशे छान्दोकाः सः देशः संस्थावः। यत्र सर्वे मिलित्वा तत्र वेदादिकस्य उच्चारणं कुर्वन्ति तत् संस्थावः इति। उत यु इति उद्यावः इत्युक्ते सङ्कलनम् इत्यर्थः। उत् उपसर्गपूर्वक द्रु धातु खञ् प्रत्ययः उद्रावः, उद्रवणम्। प्रसृ इति खञ् प्रस्रावः, मूत्रमित्यर्थः। विश्रु खञ् विश्राव, विश्रावः कीर्तिः इत्यर्थः। ऊकारान्त धातोः अपि भवति, समानमेव भवति। ऊकारान्त धातोः निर पू खञ् निष्पावः, निष्पवनम्। अभिलू खञ् अभिलावः, छेदनम्। भू खञ् भावः, भावः इत्यर्थे भवति। ऋकारान्त धातवः, ऋकारान्त धातुभ्यः अपि खञ् प्रत्ययः भवति, तद् वृद्धिः भवति, ऋकारस्य वृद्धिः भवति। यदा प्रा उपसर्गपूर्वक वृ खञ् प्रत्ययः प्रावारः, आवरणम्। आव अवस्त्र खञ् अवस्थारः, आच्छादनम्। समाहृ खञ् संहारः, संहारः। आधृ खञ् आधारः, भृ खञ् भारः इत्यादिकं भवति। ऋकारान्ते एवं भवति। पश्यतु, अवतृ अवतारः, वयं जानीमः अवतारशब्दः बहु प्रसिद्धः शब्दः। तृ धातु अवतारः खञ्जन्तशब्दः। वि स्त्र
विस्तारः उत्कृ उत्कारः उत गृ उद्गारः एजन्त धातवः ए ह्वे खञ् ह्वाय दो दो ओकारांत धातु दो खञ् दायः गै ऐकारांत गायः ध्यै ऐकारांत तत्र ध्यायः इति रूपाणि भवन्ति। इदानीम् अदुपधधातवः भवन्ति। अदुपधधातवः इत्युक्ते अकारः उपधायां भवति तादृशधातवः। पच पच इत्यत्र पकारोत्तर अकारः अस्ति उपधायाम् अस्ति। तर्हि तत्र पाकः यज यागः वद वादः पठ पाठः। इकारः उपधायां भवति चेत् कथं भवति रूपाणि इत्यपि पश्यन्तु। इकारः उपधायां भवति चेत् लेखः मिल मेलः दिव देवः विज वेगः क्षिप क्षेपः उदुपधः। तत्र पश्यतु मुज मोकः लुभ लोभः शुच शोकः युज योगः बुध बोधः सर्वे शब्दाः भवतां परिचितशब्दाः सन्ति, परन्तु अहम् एतत् कैटेगरैस् कृत्वा दर्शयन् अस्मि। तेन भवतां यदा एतेषां शब्दानां प्रयोगः यदा भवन्तः कुर्वन्ति प्रयोगं कुर्वन्ति तदा भवन्तः अवगन्तुं शक्नुवन्ति अयं शब्दः अथ एवम् एतस्य प्रयोगः इति। ऋतुपथः ऋकारः अत्र उपधायामस्ति वृ मृदुवर्धः पृथुवर्तः नृत नर्तः हर्षः वर्षः इति एतावत् अस्ति। अन्यत् निष्ठा अस्ति। निष्ठा अस्माकं न्यूना अस्ति इति कृत्वा इदानीं वयं तद् न पठामः, अग्रे गच्छामः। तर्हि अग्रे अस्ति अग्रिमं सूत्रमस्ति। तत्र एतस्मिन् प्रकरणे अग्रिमं सूत्रमस्ति स्फुरति स्फुलत्योर्घनि इति अग्रिमं सूत्रम्। तत्र अयं सन्दर्भः भिन्नः। एतेन सह सूत्रमस्ति गौणं सूत्रम् आनुषङ्गिकं सूत्रम् अत्र अस्ति। कारणम् अत्र वयं भावे इति तृतीयाध्यायस्य तृतीयपादे आस्म। इदानीम् अत्र षष्ठाध्यायस्य सान्दर्भिकं सूत्रं प्रक्रियानिमित्तं सान्दर्भिकं सूत्रमस्ति स्फुरति स्फुलत्योर्घनि इति सूत्रम्। स्फुरति इति स्फुलति इति अर्थात् कञ्जप्रत्ययपरे स्फुर धातु स्फुल धातु इति धातुद्वयं स्फुर अनन्तरं स्फुल इति धातोः किं भवति आत्वं भवति इत्यर्थः। आत्वं विधीयते। तत्र पश्यतु स्फुरति स्फुलत्योर्घनि इति। स्फुरति स्फुलत्योः इति षष्ठी द्विवचनं, घनि इति सप्तमी एकवचनम् इति एवं तस्य एवमस्ति। इत्युक्ते स्फुरतिश्च स्फुलतिश्च स्फुरतिश्च स्फुलतिश्च स्फुरतिश्च स्फुलतिश्च किं भवति तत्र इतरेतरयोगद्वन्द्वे स्फुरति स्फुलतौ इति भवति। स्फुरति स्फुलति इति भवति। स्फुरति स्फुलति इति भवति। स्फुरतिश्च स्फुलतिश्च इतरेतरयोगद्वन्द्वः स्फुरति स्फुलति इति क्रियापदम् इति तत्र शब्दः। तयोः इति अर्थे षष्ठी द्विवचनं स्फुरति स्फुलत्योः खनि खञ् प्रत्यये परे आत् स्यात्। आत् इति अत्र अनुवर्तते। प्रकरणं भिन्नमस्ति, तद्भवन्तः सर्वदा चिन्तयन्तु, अन्यथा तत्र सूत्रेषु समस्या भवति। अत्र प्रकरणमस्ति षष्ठाध्याये वयं स्मः, तस्मात् अत्र आत् इति तस्य प्रकरणस्य आदेश उपदेशे अशिति इति सूत्रम्। आदेश उपदेशे अशिति इति सूत्रात् आत् इति अनुवर्तते, उपदेशे इति अनुवर्तते, एच् इति अनुवर्तते। तत्र आत् एच् उपदेश इति तस्मात् अनुवर्तते। आदेश उपदेशे अशिति इति सूत्रम्। तत्र एवमस्ति स्फुर स्फुलचलने इति। स्फुर स्फुलचलने इत्येतयोः धातोः एचः स्थाने खनि परतः आकार आदेशः भवति इति अस्ति। स्फुर धातु स्फुल धातु उभयत्रापि गुणः भवति। पुगन्ध लघुपथस्य इति गुणः भवति। गुणः भवति चेत् तत्र स्फो इति भवति, अनन्तरं स्फो इति स्फो इति भवति। तर्हि एच् अस्ति, स्फो इति एच् अस्ति, ए ओ। तर्हि एचः स्थाने खनि परतः तत्र किं भवति आकारादेशः भवति। इत्युक्ते तत्र ओकारस्य स्थाने कः आदेशः भवति आकारादेशः भवति।
आकारादेशः भवति चेत् तत्र किं भवति स्फारः स्फालः इति रूपं भवति वस्तुतः स्फोरः स्फोलः इति भवितुमर्हति परन्तु तत्र ओकारस्य स्थाने खञ्जप्रत्यये परे आकारादेशः विधीयते इति तत्र विशेषनियमः एतस्य तर्हि अत्र वयं पश्यामः तत्र किं धातु एकवारं पश्यतु कः धातुः अस्ति तत्र धातुः कः अस्ति स्फुर स्फुर इति धातुः अस्ति स्फुर सञ्चलने इति स्फुल सञ्चलने इति उभयमपि अत्र दत्तमस्ति उभयमपि तुदादिप्रकरणे अस्ति एकं पश्यामः यदा तत्र स्फुरति इति भवति अन्य स्फुलति इति भवति भेदः स्फुरति इति धातुः स्फुरति इति प्रयोगः स्फुरति स्फुरतः स्फुरन्ति स्फुरसि स्फुरसि इदानीं न स्फुरति इत्यादिकं वयं वदामः खलु सञ्चलने इति अस्ति परन्तु भिन्न प्रयोगे तस्य आशय भावे भावः भिन्नः भवति कुत्रचित् न चलति इत्येव अर्थः यदि कोऽपि पृच्छति कमपि भवान् स्मरति वा तर्हि न इदानीं न स्फुरति इति उत्तरं न स्फुरति इत्युक्ते किमस्ति इदानीं मम न चलति सम्यक् इत्यर्थः तस्य न स्फुरति इत्युक्ते किं भवतां कंप्यूटर् कार्यं न करोति इत्यर्थः भवतः यन्त्रस्य समस्या अस्ति तत्र किं भवति बफरिंग भवति इत्यर्थः तर्हि तत्र न स्फुरति इति उत्तरं तस्य यत्र बफरिंग भवति चेत् भवन्तः वदन्ति न स्फुरति न स्मरामि इत्यादिकं तत्र न चलति इति आशयः तत्र एवमस्ति राइट वयम् अग्रे गच्छामः प्रक्रियां पश्यामः स्फुर इति धातु स्फुर इति एकं पश्यामः स्फुर इति यद् करोति तत् स्फुल इत्यत्र भवता करणीयं तदहं न वदामि कारण स्फुरति इति वदति स्फुल रकारस्य स्थाने लकारः करणीयः स्फुर अनन्तरं खञ् प्रत्ययः आ तर्हि तत्र पुगन्तलघुपदस्य इति सूत्रेण किं भवति तत्र गुणः भवति तर्हि स्फोर इति भवति राइट स्फोर इति भवति आ भवति पश्यतु अत्र स्फोर आ स्फोर इति भवितुमर्हति तर्हि अत्र वदति स्फुरति स्फुरत्योः खनि इति सूत्रेण तत्र स्फुरति स्फुरत्योर्खनि इति सूत्रेण खञ् प्रत्यये परे तत्र अत्र ओकारस्य स्थाने आकारादेशः भवति ओकारस्य स्थाने आकारादेशः भवति चेत् तत्र मिलित्वा किं भवति स्फार आ इति भवति स्फार अनन्तरम् आ इति भवति तर्हि तत्र किं भवति तद् मिलित्वा स्फार इति भवति स्फार इति भवति स्फार इति तस्मात् प्रथमा एकवचने सुप्रत्ययः सुप्रत्ययस्य ऋत्वे विसर्गे किं भवति स्फारः इति भवति एवं स्फालः इत्यपि द्रष्टव्यमस्ति स्फारः स्फालः इति तत्र अनयोः एचः आत्वं स्यात् इति सूत्रं पश्यतु अनयोः इत्युक्ते तत्र एतत् अभवत् स्फुरति स्फुरत्योः इति तत्र अभवत् राइट अनयोः आत्वं स्यात् इति तत्र अस्ति स्फारः स्फालः इति तत्र एवमस्ति अपरम् अग्रे विषयस्य अनुवृत्तिः अस्ति अर्थात् पूर्वमेव यत् उक्तं तदेव इदानीं भावे इत्यर्थे भावार्थकविषयाणाम् अनुवृत्ति एतत् मध्ये एकः विशेषविषयः आगतः अनुषङ्गिकम् एतत्तु पुरातनविषयः पूर्वविषयः सिद्धावस्थापन्ने धात्वर्थे वाच्ये धातोः खञ् स्यात् इति भावार्थे खञ् प्रत्ययः भवति इति विषयः अग्रे अनुसरति तत्र किमस्ति तत्र हृञ्धातु हृञ्हरणे इति धातुः अस्ति हृ धातु परि उपसर्गपूर्वक हृञ्धातु तत्र परि इति उपसर्गः अनन्तरं हृधातु भवन्तः जानन्ति हरति हृञ्हरणे इति तत्र खञ् प्रत्ययः भावार्थे खञ् अत्र एकः विषयः अस्ति अत्र भवन्तः जानन्तु परि इति अस्ति हृधातोः तत्र किं भवति हृधातोः तत्र अचोञिणिति इति वृद्धि भवति चेत् तत्र किं भवति हार इति भवति अनन्तरं र इति भवति तर्हि कथं भवति
परि परिहार इति भवति। परिहार इति स्थिते भवन्तः जानन्ति तदेव सूत्रम् अस्माभिः पूर्वं दृष्टम्। उपसर्गस्य खञ् अमनुष्यजाते अमनुष्ये बहुलम् इति सूत्रं वयं जानीमः। पूर्व उदाहरणे वयम् अतिसारः इत्यत्र दृष्टवन्तः। तेनैव सूत्रेण अत्र किं भवति, इकारस्य दीर्घः भवति। तर्हि परिहार इति भवति। तस्मात् प्रथमा एकवचने सुप्रत्ययः भवति। सुप्रत्ययः भवति चेत् तत्र सुप्रत्ययः भवति चेत् कथं रूपं भवति, परिहारः इति रूपं भवति। इति परिहारः इति एषः विषयः। तत्र आनुषङ्गिकतया तदपि उक्तं। तत्र कृपया पश्यतु, अत्र उपसर्गस्य खञ् बहुलम् इति सूत्रेण दीर्घः परिहारः इति रूपं भवति। इकः काशे इति, काशे उत्तरपदे, तत्र पूर्वम् एकं सूत्रमस्ति। काशे उत्तरपदे इगन्तस्यैव प्रादेः दीर्घः भवति इति। काशे उत्तरपदे काशे सूत्रमस्ति इकः काशे इति। वयं पश्यामः, इकः काशे इति सूत्रमस्ति। एतदस्ति सूत्रं, षष्ठाध्याये अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। इकः काशे इति अस्ति। तत्र पश्यतु, उपसर्गस्य दीर्घः इति। तत्र पश्यतु, इगन्तस्य उपसर्गस्य काशशब्दे उत्तरपदे दीर्घः भवति। इगन्तस्य उपसर्गस्य, अर्थात् यत्र इगन्त उपसर्गः भवति तस्य काशशब्दे उत्तरपदे किं भवति, दीर्घः भवति। उत्तरपदे तत्र नियमः अस्ति, इगन्तस्यैव काशशब्दे उत्तरपदे इगन्तस्यैव दीर्घः प्रातेः दीर्घः भवति, अन्यस्य न भवति, अन्यशब्दस्य तु न भवति इति तत्र दर्शयामः वयं। तत्र प्रकाशः इति यत्र अकारः भवति चेत् तत्र तु दीर्घः न भवति, प्राकाशः इति न भवति, प्रकाशः इत्येव भवति। अन्यथा यदा काशशब्दे परे उपसर्गस्य दीर्घः इति न भवति। तत्र पश्यामः वयं, तत्र काशशब्दे उत्तरपदे, रैट्, अत्र पश्यतु, अहं धातु दर्शयामि। एतत् पश्यतु, काश्रुदीप्तौ इति धातुः अस्ति। काश्रुदीप्तौ इति धातोः अयं शब्दः। एतत् पश्यतु, काशते, प्रकाशते इति वयं जानीमः, न काशते इति अस्ति। काशधातु, काशधातोः विषयः एषः, इकः काशे इति। काशे उत्तरपदे इगन्तस्यैव प्रातेः दीर्घः भवति इति अस्ति। उदाहरणाय अत्र वयं पश्यामः, निकाशः, नि उपसर्गपूर्वक काश, नि अनन्तरं काश इति अस्ति। नि उपसर्गपूर्वक काश, तस्मात् खञ् प्रत्ययः। तत्र नि अनन्तरं काश इति भवति, निकाश इति भवति। तर्हि अत्र दीर्घः भवति वा इति प्रश्नः। दीर्घः भवति, कदा भवति, इगन्तस्य दीर्घः भवति कदा, केवलं काशशब्दे परे भवति, अन्यत्र न भवति। इगन्तस्य दीर्घः भवति चेत् काशशब्दे परे एव भवति। सिद्धे सत्यारम्भः नियमः, नियमसूत्रमस्ति एतत् नियमसूत्रमस्ति। अत्र सिद्धे सत्ये आरम्भः अस्ति। तत्र किमस्ति इत्युक्ते अलुगुत्तरपदे इति सूत्रस्य अधिकारे भवति। तत्र पश्यतु, उपसर्गस्य खञ् अमनुष्ये बहुलम् इति सूत्रेण उपसर्गात् दीर्घः तु भवत्येव। अर्थात् अत्र दीर्घः इति सिद्धः अस्ति, अर्थात् अर्थः सिद्धः अस्ति। तत्र अर्थः सिद्धः अस्ति। सिद्धे सति पुनः किमर्थं दीर्घः इति अपरसूत्रेण विधीयते, तस्य आशयः एवमस्ति, सिद्धे सत्य आरम्भः नियमः इति। सिद्धे सत्य आरम्भः नियमः, अर्थात् तत्र यदि
यदि काशशब्दे परे इगन्तस्यैव दीर्घः भवति, अन्येषां न भवति, तर्हि अत्र दीर्घे कृते निकाश सुप्रत्ययरुक्ते विसर्गे तत्र नीकाशः इति रूपं भवति। तस्मात् इगन्तस्यैव भवति इति कृत्वा पश्यतु, प्रकाशः इत्यत्र दीर्घः नास्ति, प्रकाशः इत्यत्र दीर्घः नास्ति, प्रकाशः इत्यत्र दीर्घः नास्ति। कस्यचित् प्रश्नः वा अहं न जातवान्, कोऽपि आकाशः इति लिखितवान् अस्ति चाट् बाक्स् मध्ये। आकाशः इति आ उपसर्गः अस्ति, तत्र दीर्घः कृतः नास्ति, तद् उपसर्गः एव दीर्घः अस्ति, तेन कारणेन आकाशः इति भवति। तत्र मया कृतं नास्ति, आकाशः इति पूर्वमस्ति, तदनन्तरम् अहं दीर्घं कृत्वा आकाशम् इति न कृतवान्। तत्र आकाशः इति एवमेव अस्ति, आ इति उपसर्गः दीर्घः, तेन कारणेन आकाशः इति अस्ति, अन्यथा न भवति तत्। इदानीम् एतस्य विषये अधिकविवरणं श्वः। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।